ोपशान्तै नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरै व्यासं वसिष्ठक्ते गौतमकल्मषं दासरात्मजं वन्दे सुखतातं ततो व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे वै ब्रह्मनिदये वासिष्ठाय नमो नमः शुद्धाय नित्याय परमात्मने सैवरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धना उचते नमस्तस्मै विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभ विष्णवे शिवैशम्पायनौ वाच श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाव्यभाषता श्रियुधिष्ठिरौ वाच किमेकं दैवतं लोके किं वा परायणं स्वन्तर्कं कमर्चन्त प्राप्तुर्मानवासवं च किं च पन्मुच्यते चतुर्जन्मसंसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवं पुरुषोत्तमं पुरुषस्य पुरुषस्ततः तमेव नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्य मानस्तमेव मदिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्निक्तं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं भवे। लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्यन्नरस्वता परमम्यो महत्ते च परमम्यो महत्तपः परमम्यो महद्ब्रह्म परमम्यपरायणं पवित्राणां पवित्रम्यो मङ्गलानां च मङ्गलं युगतं देवतानां च भूतानां यो विरपिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् चक्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं मे शृणु पापयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिपरिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो नष्टोप्तता देवो भगवान् देवकीसुतः मृतांसुद्भवो बीजं दीर्तिर्देवकिनन्दनः त्रिसामारुदयं तस्य शान्तर्ते विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरुपदैत्यान्तं नमामि पुरुषोत्तमं तस्य श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान्दहा श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरतिबीचं देवकी नन्दनसृष्टेति शक्तिः सोगणो देव इति परमो मन्त्रः चक्रेति शङ्करुन्नन्दकी चक्रीतिकीलकं सार्गतन्वागदादरैत्यस्रं नेत्रम्

क्षीरोधन्वत्प्रदेशै शुचिमणिविलसत्सैकतेर्मुक्तिकानां मलाकृप्ता समस्तस्फटिकमणिनिकैर्मुक्तिकैर्मण्डिताङ्गः शुभ्रैराभ्रैरदभ्रैरुपरिविरचितैर्मुक्तपीयूषावर्षैः आनन्देन पुनियादरिलन्न गदाशङ्खपाणिर्मुकुन्दः भोपाधौ यस्य नाभिव्यदसरनीलश्चन्द्रसूर्यौ च नेत्रे कर्णावासशिरोत्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तम्यस्य विश्वं भोगि भोगिगन्धर्वदयत्रे चित्रं रं रम्यते तं त्रिभुवनपुशं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवा सुरेशम् सुरे गणनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिरुत्यानगम्यं वन्दे विष्णुं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकाय दाक्षं विष्णु वन्दे सर्वलोकैखनाथं मम समस्तभूतानामादिभूताय गोवृते अनेकरूपरूपाय विष्णवे श्रु विष्णवे शृण्डुचक्रं सपीतवस्त्रम् सपीतवस्त्रं सहारवक्षश्चलशोभिकौसुभं नमामि विष्णुसा चतुर्भुजं छायां पारिजातस्या हैनसिंहासनोपरि आसीनमम्बुजशामयताक्षमकृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ओ मंत्रस्थ नाम समाश करंदि अमृतांशु बावो वीरु जैसा बिंदु सूर्य सुराहा अवश्य धन्य दर्शेतो संतेदर्मा प्रायमा पुरुष बावले भवनातो विमानितो विमानतो नित्य मायु महाशना अदृश्यों वैतरुपस्या सहस्रजननज्ञ इच्छो इचिता इच्छितेश्वर शिकंद्री नमुशोरुजा रोधा

केशवस्य महात्मनः नाम्ना सहस्र दिव्यानामशेषेण नित्यं यश्चापि करी नाशुभं प्राप्ति या किञ्चित् सौमुद्रेन च

ईमां समापनीयना श्रद्धा भक्ति समवृता येजे तकमा श्री गुरुदेव नमः ब्रह्मा जनकाय नमः कैतभ सुरमद्दराय नमः श्री दराय नमः कामजनाय नमः शेषशायिने नमः जगपूजाय नमः आज नमः श्री नमः शांतभाते नमः जनार्दनाय नमः पीतमरुताय नमः देवाय नमः

कपीदाय नमः ध्रुवाय नमः